नशने अभि ततो विराड जायत विराजो अधिपूरुषः स जातो अत्यर्चरपश्चाद्भूमिमथो पुरा तस्माद्जगन्नाथप्रभुतः सम्भृतं प्रघदाज्यं पशुस्तांशक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्जगन्नास्त्रबहुतरिचः सामानि जग्निरे छन्दाग्वंसि जग्निरे तस्माद्यजुस्तस्माद्दजायत तस्माद्स्वा अजायन्त जे केचो भयादतः गावो हरिग्निरे तस्माद्जाता अजावयः तञ्जग्नं बर्हिः प्रोक्षन् पुरुषञ्जातमग्रतः तेन देवा अयजन्त साध्यारिकेश्च ये यत्पुरुषं व्यददुः कतिधा व्यग्लपयन्नामुखं किमुष्यासीत् किं बाहो किमुरूपादा उच्येते ब्राह्मणो समुखमासीत् बाहुराजन्यः कृतः ऊरु तदुष्यजित वैश्यः पृथिव्याग्ं शूद्रो अजायत चन्द्रमा मनसो जातकक्षोः सूर्यो वजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंशिष्णोर्द्योः तमस्तदा पृथिव्यां भूम्रदिशः श्रोत्रात्तधारूकाम् अकल्पयन्नाजत्पुरुषेण हविखा देवाजिग्नमतन्वत वसन्तो शासीदाज्यं ग्रीष्मैर्मः शरद्धभिः सपदाश्यासन् परिधस्त्रिः सप्तसमिदः कृताः देवाजिग्जगनं तन्वाना अवधनं पुरुषं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमन्य सन्नासेहनाकं महिमानः सचन्द्रपूर्वे साध्याः सन्ति देवाः अर्यः संव्रतः पृथिव्यैरसचष्टकर्मणः समवर्तदाग्रे तस्य तुष्टाविदद्रूपमे तन्मर्तस्य देवत्वमाजानमग्रे वेद हमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वा तीव्रतुमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वाजो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्यातस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपामश्विनौ व्याप्तं ईशन्निघानां मुम्बैघानः सर्वलोकं मयिघान्